देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। उत्सव प्रियाः प्रियदर्शकाः नमस्कारः। वार्तावल्याः वैशिष्ट्यपूर्णेऽस्मिन् नूतने अंके भवतां भवतीनां च स्वागतम्। अहमस्मि सञ्जयः, इयं च विद्यते मम सहयोगिनी ऋचा। वार्तावली पक्षतः नवरात्रि पर्वणः सर्वेभ्यः भूरिशः अभिनन्दनानि। सञ्जय, अस्माकं दर्शकान् अवबोधयतु अद्यतन आकर्षणबिन्दवः। अवश्यम्। अद्यतन वार्तावल्याः प्रमुखवैशिष्ट्यानि सन्ति लातविया विश्वविद्यालयस्य संस्कृतविभागस्य प्राक्तनाध्यक्षा सिग्मा अंक्रावा महोदयया सह संवादः, विजेतुर्नामोद्घोषणं तथा च याभ्यां पूर्वं सम्यक् भोजनविधिः अस्माभिः शिक्षिता ताभ्यां सम्प्रति का नूतना विधिः आनीता, का च शिक्षा प्रदीयते इति ज्ञातुं भवन्तः स्वदृष्टिं माप्सारयन्तु। नवरात्रि पर्वणः एकत्र तु देव्याः दुर्गायाः प्रसादः, अपरत्र श्रीरामचन्द्रस्य जीवनचरितं स्मरन्तः तस्य कृपाप्रसादमपि प्राप्नुमः। आगच्छन्तु तर्हि अद्यतन शुभाषितमाध्यमेन भगवतः श्रीरामचन्द्रस्य आदर्शान् आत्मसात् कुर्मः। प्रपन्नाखिलानन्ददोहं प्रपन्नं प्रपन्नार्तिनिःशेषनाशाभिधानं तपोयोगयोगीश भावाभिभाव्यं कपीशादिमित्रं भजे राममित्रं कपीशादिमित्रं भजे राममित्रम्। जो शरणागतों को सब प्रकार आनंद देने वाले और उनके आश्रय हैं, जिनका नाम शरणागत भक्तों के संपूर्ण दुखों को दूर करने वाला है, जिनके तप और योग पर बड़े बड़े योगी ध्यानस्थ होते हैं तथा जो सुग्रीव के मित्र हैं, उन राम को मैं भजता हूं। He who showers blessings on those who seek shelter, whose very name vanquishes all sorrows, whose penance and principles are a subject of contemplation, and who is a friend of Sugriv, to that Lord Ram, friend of the devotee, I bow in prayer. सत्यं कराविव शरीरस्य नेत्रयोरिव पक्ष्मणि अविचार्यं प्रियं कुर्यात् तन्मित्रं मित्रमुच्यते। सम्प्रति वयं विविध वैश्विक वार्तावृत्त संविलिते केन्द्रज प्रभागे प्रवाही वार्ताः प्रति अग्रेसरामः। उच्चतम न्यायालयेन राष्ट्रीय न्यायिक नियुक्त्यायोग प्रकरणम् आलक्ष्य एतन्नूतनाधिनियमस्य असंवैधानिकतां प्रतिपाद्य संविधानस्य 99 संख्याकं संशोधनमपि अस्वीकृतम्। प्रधानमन्त्री नरेन्द्र मोदी सुभाष चन्द्र बोसस्य पारिवारिकैः सदस्यैर्मेलनं व्यदधात्। केन्द्र प्रशासनेन आगामि जनवरी मासस्य 23 दिनाङ्कम् आरभ्य नेताजी सम्बद्ध गोपनीय प्रपत्राणि सार्वजनीनानि विधास्यन्ते। केन्द्र प्रशासनेन हैदराबादस्थ प्रक्षेप्यास्त्र परिसरस्य नाम एपीजे अब्दुल कलाम प्रक्षेप्यास्त्र परिसरो विहितः। प्रधानमन्त्रिणा रक्षानुसन्धान विकास संघटन केन्द्रीय परिसरे पूर्व राष्ट्रपतेः प्रतिमा अनावृता। प्रथितशिल्पकारेण सुदर्शन पटनायकेन समुद्रतटे बालुकाभिः आरेखिकं चित्रं विनिर्मीय तस्मै श्रद्धाञ्जलिः समर्पितः। प्रधानमन्त्री मोदी मुम्बईनगरे बाबा साहब भीमराव अम्बेडकर स्मारकस्य आधारं स्थापितवान्। स्मारकस्यास्य निर्माणं भारतरत्नाम्बेडकरस्य चैत्यभूमिं निकषा 12.5 प्रहलमितायां भूम्यां विधास्यते। राष्ट्रपतिः प्रणव मुखर्जी इस्राएल, जॉर्डन, फिलिस्तीन देशानां यात्रां व्यदधात्। एभिर्देशैः सह पृथक् पृथक् नैके सन्धयो जाताः। यात्रावसरे राष्ट्रपतिः इस्राएल देशस्य नेसे इत्याख्यं संसदमपि सम्बोधितवान्। सीबीआई द्वारा बैंक ऑफ बड़ौदा माध्यमेन हांगकांग देशे अनुमानतः 6,000 कोटि रूप्यक परिमितम् अवैध धन प्रेषणम् अभिलक्ष्य 50 स्थलेषु अकस्मात् निरीक्षणकर्म सम्पादितम्। तीव्र कन्दुकक्षेपकेन जहीर खानेन अन्ताराष्ट्रिय क्रिकेट स्पर्धातः स्वीयः संन्यासः समुद्घुष्टः। असौ अन्ताराष्ट्रिय क्रिकेट प्रतिस्पर्धासु 10,600 क्रीडकान् बहिष्कृतवान्।
नेपालस्य नूतनः प्रधानमन्त्री केपी शर्मा ओली भविष्यति। देशस्य वर्तमान प्रधानमन्त्रिणः 49,200 विरुध्य असौ 38,300 मतैर्निर्वाचितः। प्रधानमन्त्री मोदी केपी शर्माणं शुभकामनाः ज्ञापितवान्। स्कॉटलैंड देशे लब्धजन्मानम् एंगस् डिएटेनम् उपभोग दारिद्र्य कल्याण विषयाधृत शोधकार्येभ्यः एतद्वर्षीयार्थशास्त्रस्य नोबेल पुरस्कारः प्रदास्यते। रॉयल स्वीडिश एकेडमी ऑफ साइंसेज इत्याख्यया एतत् पुरस्कार प्रदात्र्या संस्थया इयं घोषणा विहिता। शारदीय नवरात्र पर्व अशेषेऽपि देशे हर्षोल्लासपूर्वकम् आमान्यते। 10 दिवसं यावत् प्रचलिष्यमाणे च पर्वण्यस्मिन् दुर्गादेव्याः नवसङ्ख्याकरूपाणां पूजनार्चनादिना सहैव रामलीला मञ्चनमपि समनुष्ठीयते। अपरत्र गुजरात महाराष्ट्रादि राज्येषु गरबा डांडिया पर्वणोः उत्साहोदरी दृश्यते। देश विदेश घटनाक्रमावलोकनस्य पश्चात् एहि मिलामः अस्माकं भारतीय संस्कृतेः भाषायाश्च मित्रं प्रोफेसर सिग्मा अंक्रावा महोदयया सह। सा सर्वदा अस्माकं संस्कृतेः प्रचार प्रसारे निरता वर्तते। आज हमारे साथ हैं लातविया विश्वविद्यालय की भारतीय अध्ययन तथा संस्कृति विभाग की भूतपूर्व अध्यक्षा प्रोफेसर डॉक्टर सिग्मा अंक्रावा। नमस्ते। नमस्ते। मैं डीडी न्यूज़ की तरफ से आपका स्वागत करती हूँ। आप भारतीय अध्ययन तथा संस्कृति विभाग की अध्यक्ष रही हैं लातविया विश्वविद्यालय में, तो वहाँ पर आपके अध्यापन के विषय क्या क्या रहे हैं? I come from the University of Latvia, which is the biggest university in our country, and 3 years ago our university decided to open the Center of Indian Studies and Culture. I was appointed the head of this center. At this stage we are teaching Hindi language, Farsi language and yoga. Our university has signed memorandums of understanding and is cooperating with Jawaharlal Nehru University, the University of Madras and the University of Hyderabad. संस्कृत भाषा के बारे में आपके क्या विचार हैं? Thank you very much for your question. Before the Second World War, in Latvia there were several outstanding linguists who knew Sanskrit and who could teach it to students. And at that time, comparative linguistics was developing with very good results. And it's very sad that after the Second World War, we have never had a Sanskrit specialist at our university. And that's why my great hope is that the younger generation of Latvian linguists will come over to India to study here and do this comparative work. Because we have very similar grammar, we have very similar structure of sentences, we have the same phonetics and a lot of common words in Sanskrit. Like tatvamasi in Sanskrit, in Latvian we say tas tu esi. So a lot of other phrases like vājumāta, virvara, well, we can translate into Latvian without any difficulties, because in Latvian they sound practically the same. So I'm really looking forward to Sanskrit studies being developed also in our university. भारत के बारे में आपकी क्या दृष्टिकोण है? Thank you for the question. First time when I came to India, it was in 1981. And I have to tell you, India has developed very fast and very quickly. And I'm very pleased to see this. But there are also certain things I'm not so happy about. And I think you should educate the population to be nature conscious.
Because if your Prime Minister says that Earth is our mother, then how can you throw dirt into the face of your mother? This has to be changed all over India. And India has such potential, youth growing. They shouldn't do this. Look at Dev Sanskriti University, how they preserve nature. I think all India can learn from this. भारतीय संस्कृति और लातवियन संस्कृति में क्या-क्या समानताएं हैं? First of all, we have similarities in language because Latvian and Lithuanian are the oldest spoken Indo-European or Arya languages in contemporary Europe. And we have preserved a lot of ancient grammatical forms and words. So, for example, Darvaza, Kamra, Sapna, Virvara, and so on and so forth, Ratha, Madhu, I can count endless number of words probably. Some more similarities come from preservation of our cultural heritage. In very ancient times, on the territory of Latvia, Lithuania, and Prussia, as it was those days, the cult of Ashvamedha was practiced the same as in ancient India. भारतीय संस्कृति की वो कौन-कौन सी विशेषताएं हैं जो वैश्विक स्तर पर स्वीकार करने योग्य हैं? Well, what appeals, I think, to the whole of the world is that in India, ancient cultural heritage is so very well preserved and honored. Another thing, that family values are kept in high regard. And of course, the ancient traditions of yoga and Ayurveda, which keep holy spirit in a holy body and wholesome spirit in a wholesome body. आपने ये सुंदर बेल्ट पहनी हुई है, इसका कोई प्रतीकात्मक महत्व है और आप हमें लातवियन हस्तकला के बारे में भी कुछ बताइए. This is the belt of Lielvārde. Lielvārde is a place in Latvia on the banks of river Daugava. It represents the very process of creation from primordial ocean to creation of matter and life on the earth up to cosmic harmony. There are also elements which are well known in India, like swastika and like this morning star. धन्यवाद. Dhanyavad. सत्यमेव प्रोक्तम खलु लोकविश्रुत शायरेण इकबालवर्येण कुछ बात है कि हस्ती मिटती नहीं हमारी. तथा अस्माकम् अस्तित्वम् अतिसारल्येन प्रनष्टुं नैव भवितुं शक्यते. यतो हि बाल्यकालादेव आचार्याः अत्र शिक्षयन्ति यत् किमपि जीवने घटितं भवति तत् सर्वम् ईश्वरस्य प्रसादं मत्वा स्वीकुर्वन्तु इति. अहो अत्युद्भुतं कियत् गूढज्ञानम् उक्तवती भवती. परन्तु न सर्वैः परिज्ञायते प्रसाद निर्माण विधिः. तर्हि प्रस्तूयते पुनः शिक्षक बालकौ प्रसाद निर्माणस्य विधिम् आदाय. अस्माकं पाकशालायाम् आगच्छन्तु, सुस्वागतम्. आवाभ्यां मुख्यतया देवदर्शनार्थं मन्दिरं गम्यते. सत्यमुक्तं चेत् न केवलं देवदर्शनार्थं किन्तु देवप्रसादार्थमपि. अन्य प्रतीक्षमाणेभ्यः भक्तेभ्यः अपि प्रसादं रोचते. एकस्मिन् दिने प्रसादं खादिता मया चिन्तितः कथम् उत्कृष्टं पञ्चामृतं क्रियते इति प्रश्नः उत्पन्नः. पञ्चामृतस्य विधिः कः? बहु संशोधनानन्तरं पाककृतिं प्राप्य आवाम् इदानीं भवन्तं सूचयिष्यावः. सावधानेन शृण्वन्तु. सावधानता आवश्यकी. नैवेद्यार्थं पञ्चामृतम् उचितरीत्या करणीयम्. सर्वप्रथमं स्नानानन्तरं शर्करां, दधिं, क्षीरं, मधुं, घृतं च
संस्थापयन्तु ततः प्रभृति सम्यक् मिश्रणं कुर्वन्तु। भवान् पातयतु, अहं मिश्रणं करोमि। अन्धपङ्गुन्यायः। एकः अर्चकः कैलासनाथः इति नाम्ना एतस्मिन् विषये स्व अभिप्रायं प्रकाशितवान्। सः उक्तवान्, संचिन्न सेवफलं, संचिन्न काटिनं, एलिकाचूर्णं, शकलित उत्पक्वानि कदलीफलानि, केसरींश्च मिश्रणं कुर्वन्तु। पंचामृतम् अवलोक्य महत् सुखं जायते, बहु रुचिकरम् इति भाति। नैवेद्यानन्तरं पश्यामः। इदानीम् आगच्छतु, आवां देवाय समर्पयावः। ॐ सत्यं वचनेन परितुष्टामि। बहु शोभनं। भवन्तः अपि विधिमेनमनुसृत्य स्वगृहे प्रसादनिर्माणं कुर्वन्तु। अनेनैव अशेषेऽपि देशे नवरात्रिपर्वणः हर्षोल्लासः दरीदृश्यते। तर्हि शीघ्रमेव चलामः संस्कृतशिक्षणं प्रति, यत्र अस्माकं शिक्षिका नवरात्रपर्वणः वैशिष्ट्यानि बोधयति। नमस्कार। हमारा देश भारत विभिन्नताओं का देश है। आजकल पूरे भारत में अलग अलग राज्यों में नवरात्र का त्योहार अलग अलग तरीके से मनाया जा रहा है। तो चलिए आज हम इसी विषय में बात करते हैं। हमारा पहला वाक्य है, नवरात्रं यथा नाम्ना सूच्यते नवदिवसानां पर्व वर्तते। नवरात्रं यथा नाम्ना सूच्यते नवदिवसानां पर्व वर्तते। नवरात्रं यथा नाम्ना सूच्यते नवदिवसानां पर्व वर्तते। इदं पर्व भारतस्य भिन्न भिन्न राज्येषु पृथक् पृथक् रूपेण आमान्यते। इदं पर्व भारतस्य भिन्न भिन्न राज्येषु पृथक् पृथक् रूपेण आमान्यते। इदं पर्व भारतस्य भिन्न भिन्न राज्येषु पृथक् पृथक् रूपेण आमान्यते। यथा गुजरात राजस्थानयोः गरबा डांडिया इति नाम्ना क्रीड्यते। यथा गुजरात राजस्थानयोः गरबा डांडिया इति नाम्ना क्रीड्यते। यथा गुजरात राजस्थानयोः गरबा डांडिया इति नाम्ना क्रीड्यते। इत्थमेव वङ्गप्रदेशे विशेषेण दुर्गा पूजा आयोज्यते। तत्र पूजामण्डपाः आकर्षकाः मनोहराः च भवन्ति। इत्थमेव वङ्गप्रदेशे विशेषेण दुर्गा पूजा आयोज्यते। तत्र पूजामण्डपाः आकर्षकाः मनोहराः च भवन्ति। इत्थमेव वङ्गप्रदेशे विशेषेण दुर्गा पूजा आयोज्यते। तत्र पूजामण्डपाः आकर्षकाः मनोहराः च भवन्ति। उत्तरभारते तु अस्मिन् समये प्रामुख्येण रामलीलाः आयोज्यन्ते। उत्तरभारते तु अस्मिन् समये प्रामुख्येण रामलीलाः आयोज्यन्ते। उत्तरभारते अस्मिन् समये प्रामुख्येण रामलीलाः आयोज्यन्ते। त्योहारों के इस मौसम का आप सब खूब आनंद लीजिएगा, पर वार्तावली देखना मत भूलिएगा। अगले सप्ताह फिर मिलने का वादा करते हुए मैं आप सबसे विदा लेती हूँ। दशहरा, दुर्गा पूजा और नवरात्रों की आप सबको बहुत बहुत शुभकामनाएं। धन्यवाद। नमस्ते। उत्सवस्य एव सुमधुरे परिवेशे सम्प्रति आनन्ददायकं परिधिप्रभागं प्रति अग्रेसरामः। जानीमो वयं यत् हे रोम रोम में बसने वाले राम श्री रामचंद्रस्य भक्ति विषयक गीतस्य अस्य स्पर्धा परिणाम ज्ञातुं समुत्सुकाः सन्ति भवन्तः। हे रोम रोम में बसने वाले राम, जगत के स्वामी, हे अंतर्यामी, मैं तुझसे क्या मांगू। नूनं हर्षस्य विषयोऽयं यत् स्पर्धायाम् अस्याम् अस्माभिः नैके समीचीनाः अनुवादाः अधिगताः। हे रोम
मुझ पर सब कुछ छोड़ चुकी हूँ, आस का बंधन तो। संगीतकार साहिर लुधियानवी द्वारा रचितास्य गीतस्य गेयतानुकूल विशुद्ध मौलिकानुवाद प्रेषणाय अद्यतन विजेता वर्तते मुम्बईतः राजेन भावे महोदयः। हे रोम रोम सु निवसन श्री प्रभुरा, हे रोम रोम सु निवसन श्री प्रभु राम त्रिभुवन स्वामी, हे अंतर्यामी अहं किं याचे त्वाम्, अहं किं याचे त्वाम्। हे रोम रोम सु निवसन श्री प्रभु आशापाशं त्यक्तवत्यहं त्वदुपरि मम सर्वस्वं न्यस्तम्, आशापाशं त्यक्तवत्यहं त्वदुपरि मम सर्वस्वं न्यस्तम्। नाथ किमर्थं चिन्तये किं, नाथ किमर्थं चिन्तये किं, जानीषे क्रियमाणं त्रिभुवन स्वामी, हे अंतर्यामी अहं किं याचे त्वाम्, अहं किं याचे त्वाम्। हे रोम रोम सु निवसन श्री प्रभु राम, हे रोम रोम सु निवसन श्री प्रभु लभते यस्तव पदरजः कणा, उपलः परिवर्तते हीरके, लभते यस्तव पदरजः कणा, उपलः परिवर्तते हीरके। भाग्यमहं प्राप्नुवं हि अद्य तव चरणेषु धाम त्रिभुवन स्वामी, हे अंतर्यामी अहं किं याचे त्वाम्, अहं किं याचे त्वाम्। हे रोम रोम सु निवसन श्री प्रभु किं तव रूपं कः जानीते, यस्त्वत्सदृश सह जानीते, किं तव रूपं कः जानीते, यस्त्वत्सदृश सह जानीते। तव कर्माभ्यः कथं ददाम, तव कर्माभ्यः कथं ददाम, शुभाशुभानां त्रिभुवन स्वामी, हे अंतर्यामी अहं किं याचे त्वाम्, अहं किं याचे त्वाम्। हे रोम रोम सु निवसन श्री प्रभु राम त्रिभुवन स्वामी, हे अंतर्यामी अहं किं याचे त्वाम्, अहं किं याचे त्वाम्। हे रोम रोम सु निवसन श्री प्रभु महोदय, भूरिशः वर्धापनानि भवते चाय कॉफी पानार्थं पारितोषिकमिदम् उपायनीक्रियते। सम्प्रति
भावी स्पर्धारूपेण सुविख्यातसङ्गीतकारस्य स्वर्गीय पंडित रवीन्द्र जैन महोदयस्य सुविख्यात चितचोर चलचित्रस्य सुमधुरं गीतमेकं प्रस्तूयते जब दीप जले आना। जब दीप जले आना, जब शाम ढले आना, जब दीप जले आना, जब शाम ढले आना, संकेत मिलन का भूल न जाना, मेरा प्यार न बिसराना। वार्तावली पक्षतः रवीन्द्र जैन महोदयाय श्रद्धा सुमनाञ्जलिं समर्प्यते। अस्य गीतस्य गेयतानुकूल विशुद्ध मौलिकानुवाद प्रेषणाय अन्तिमावधिः वर्तते अस्य मासस्य 28तमः दिनाङ्कः। अनयैव रीत्या अस्मिन् सप्ताहेऽपि अस्माभिः प्राप्तानि भवतां प्रतिस्पन्दनानि। सोहनलाल गौर महोदयः वदति, कार्यक्रमोऽयं राष्ट्रस्य एकतायै सभ्यतायै संस्कृतेश्च पोषणाय एकः सुष्ठुः कार्यक्रमः। सुषमा मिश्रा अभिधत्ते वार्तावली कार्यक्रमः संस्कृतेन स्वप्निलः कार्यक्रमः अस्ति। यथा वयं कदाचित् स्वप्नं दृष्टवन्तः दूरदर्शनवाहिनीषु संस्कृतेन कार्यक्रमाः भवेयुः, अधुना ते स्वप्नाः साकाराः जायमानाः सन्ति। बृहस्पति मिश्रा ब्रूते, भवतां वार्तावली कार्यक्रमः प्रेरणात्मकः, ज्ञानात्मकः, भाषाबोधकः च अस्ति। अस्य कार्यक्रमस्य मम कुटुम्बः, अहं च नियमिताः दर्शकाः स्मः। राधा वल्लभ शर्मा ब्रूते यत् कार्यक्रमोऽयं मह्यं नितरां रोचते। आयत्यामपि एवमेव भवतां मार्गदर्शनम् अपेक्षते। एतदर्थम् अस्माकम् अन्तर्जालीय सङ्केतावलिः विद्यते ddnewsforsanskrit@gmail.com। ट्विटर माध्यमीयम् अस्मदीय नूतन संपर्कं सोत्साहम् उपयुज्यते इति तु नूनं हर्षविषयोऽस्ति। मधुमधुरा वार्तावली इयं सम्प्रति समाप्तिमाप्नोति। अनुज्ञायन्तां तावत् आगामी सप्ताहे पुनरागमनाय। भवेत् तावत् शुभं मंगलं। नमस्कारः।